CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। 12 पाठः पृष्ठसङ्ख्या 27 पृष्ठस्य दक्षिणभागे एकं QR कोड् अस्ति। अत्र QR कोड् मध्ये पाठसम्बद्धाम् अन्यां सामग्रीं प्राप्नुमः। पाठस्य नाम अस्ति वीराङ्गना पन्ना धाया। एषा भारतभूमिः वीराणां त्यागधनानां भूमिः अस्ति। सर्वे भारतीयाः एषा भूमिः अस्माकं माता इति वदन्ति। अथर्ववेदे माता भूमिः पुत्रोऽहं पृथिव्याः इति उक्तम्। मातृभूमेः रक्षणार्थं भारतीयाः सर्वस्वम् अर्पितवन्तः। एतादृशानां भारतीयानां गणनायां महिलानां प्रभूतं योगदानम् अस्ति। त्यागे वीरतायां च महिलाः शत्रुनिबर्हणाः आसन्। एतादृशीषु वीराङ्गनासु राजस्थानस्य पन्नाधाया काचित् विशिष्टा वीराङ्गना आसीत्। एषा साहसस्य, त्यागस्य, निष्ठायाः च अद्वितीया मूर्तिः आसीत्। अस्मिन् पाठे तस्याः त्यागस्य, पराक्रमस्य च वर्णनं कृतम्। एषा इतिहासस्य स्वर्णिमाक्षरैः लिखिता घटना अस्ति। पाठे एकं चित्रं प्रदत्तम् अस्ति। चित्रे काश्चन महिलाः सन्ति। अधोवस्त्रं धारयन्ति लहङ्गा इति कथ्यते। उपरि उत्तरीयं वर्तते। तेषां मस्तके बोडला इति आभूषणमस्ति। गले च हारं वर्तते। पृष्ठसङ्ख्या 28 षोडशे शतके मेवाड़नगरे महाराणा संग्रामसिंहः इति सुविख्यातः महाराजः आसीत्। तस्य द्वौ पुत्रौ विक्रमादित्यः उदयसिंहः च आस्ताम्। महाराणा संग्रामसिंहस्य भ्राता पृथ्वीराजः बनवीरः पृथ्वीराजस्य 18 पुत्रेषु अन्यतमः। स बनवीरः महाराणा संग्रामसिंहस्य प्रथमं पुत्रं विक्रमादित्यं छलेन मारयित्वा मेवाड़स्य शासनम् अकरोत्। ततः परमपि सः दुष्टबुद्धिः अचिन्तयत् यत् अहम् एकः एव उत्तराधिकारी भवेयम्, न कोऽपि मम प्रतिस्पर्धी स्यात् इति। अतः कदाचित् रात्रौ सः उदयसिंहः मारयितुं कुतन्त्रम् अरचयत्। तज्ज्ञात्वा पन्नाधाया उदयसिंहस्य शयनस्थाने स्वपुत्रं चन्दनं शायितवती। सा तस्य दुष्परिणामं जानाति स्म। बनवीरः उदयसिंहस्य शयनागारम् आगच्छत्। तत्र सुप्तः चन्दनः एव उदयसिंहः इति मत्वा बनवीरः चन्दनम् अमारयत्। अत्र द्वे चित्रे स्तः। प्रथमे चित्रे एका महिला लघुबालकं शयनं कारयति। मन्ये सा पन्नाधाया इति। द्वितीये चित्रे एकः दुष्टः राजा स्वहस्ते खड्गं धारयित्वा बालकस्य उपरि प्रहारं करोति। एका महिला पन्नाधाया छन्नवत् सर्वं पश्यति। पृष्ठसङ्ख्या 29 पन्नाधायायाः निर्णयः अकल्पनीयः आसीत्। व्यक्तिहितं न राष्ट्रहितम् एव श्रेष्ठम् इति सा जानाति स्म। तस्याः पुत्रस्तु दिवङ्गतः। परं सा मेवाड़ राज्यं बनवीरस्य कुतन्त्रात् अरक्षत्। कालान्तरे सः एव उदयसिंहः युद्धे बनवीरं हत्वा मेवाड़ राज्यस्य राजा अभवत्। तस्य पुत्रः एव पराक्रमी योद्धा महाराणा प्रतापः। सः प्रतापः शौर्येण भारतीयानां हृदये चिरं स्थानं प्राप्नोत्। कथ्यते एव यदि पन्नाधाया स्वपुत्रस्य बलिदानं न अकरिष्यत् तर्हि उदयसिंहः न अभविष्यत्। यदि उदयसिंहः न अभविष्यत्
तर्हि महाराणा प्रतापः अपि न अभविष्यत्। पन्नाधायायाः त्यागः शौर्यं च जगति आचन्द्रार्कं तिष्ठति। भारतीये इतिहासे वीराङ्गनानां गणनासु पन्नाधाया महत्तमः स्थानं प्राप्नोत्। पन्नाधायायाः बलिदानं सर्वान् शौर्यं, राष्ट्रभक्तिं, कर्तव्यनिष्ठां, बलिदानं, विवेकं च शिक्षयति। उच्यते एव यदि पन्नाधाया न भविष्यत् तर्हि कुतो राणा प्रतापः। अत्र महाराणा प्रतापस्य चित्रं प्रदत्तमस्ति। अश्वे सः आरोहमानः अस्ति। तस्य हस्ते तोमरः अस्ति। आयुधं धृत्वा सः अश्वं चालयति। सैनिकस्य कवचमपि धारयति। पृष्ठसङ्ख्या 30 वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। त्यागधनानां, त्यागमूर्तीनां, बलिदानियों की, ऑफ पीपल हु सेक्रीफाइस एवरीथिंग, सर्वस्वम, स्वीयं संपूर्णम, अपना सब कुछ, वंस एवरीथिंग, प्रभूतम, प्रचुरम, अधिक, अबंडेंट। अरे विनाशकाः, शत्रुओं का विनाशक, रिपीट, डिस्ट्रॉयर्स ऑफ एनिमीज। वीरांगनासु, वीर नारीषु, वीर नारियों में, अमंग ब्रेव वुमेन, साहसस्य, वीरतायाः, साहस का, ऑफ करेज। स्वर्णिमाक्षरैः, सुवर्णाक्षरैः, सोने के अक्षरों से, विद गोल्डन लेटर्स। षोडशे शतके, षोडश शताब्द्यां, 16वीं शताब्दी में, इन द 16th century। छलेन, वंचनेन, कपट से, बाय डिसिप्शन, कुतंत्रम, कुचक्रम, षड्यंत्र, इविल प्लॉट, अद्वितीयम, अनुपमम, सर्वोत्कृष्ट, मैचलेस। धाया, धात्री, धाय अथवा दाई, वेट नर्स। आस्ताम, अभवताम, दो थे, टू वर प्रेजेंट। अन्यतमः, बहुषु एकः, बहुतों में एक, वन ऑफ मैनी। दुष्ट बुद्धिः, दुर्बुद्धिः, दुष्ट बुद्धि वाला, एविल माइंडेड। प्रतिस्पर्धी, स्पर्धालु, प्रतिद्वंदी, कॉम्पिटिटर। मारयितुम, हंतुम, मारने के लिए, टू किल। कदाचित, कस्मिंश्चित् समये, कभी, समटाइम। शायितवती, शयनं कारितवती, सुलाया, पुट टू स्लीप। दुष्परिणामम, कुपरिणामम, अनिष्ट को, बैड आउटकम। शयनागारम, शयन प्रकोष्ठम, सोने के कक्ष को, बेडरूम। कल्पनातीतः, अकल्पनीयः, चिंतन से परे, बियॉन्ड इमेजिनेशन। व्यक्तिहितम, निजहितम, स्वार्थ, सेल्फ इंटरेस्ट। पृष्ठ संख्या 31 राष्ट्रहितम, देश कल्याणम, राष्ट्र का हित, नेशनल्स इंटरेस्ट। श्रेष्ठम, शीर्षस्थानीयम, सर्वोपरि, हाईएस्ट। कालांतरे, परवर्ती समये, कुछ समय के बाद, लेटर ऑन। हत्वा, मारयित्वा, मारकर, हैविंग किल्ड। पराक्रमी, विक्रमी, वीर, वेलोरस, योद्धा, युद्धे समर्थः, सैनिक, वॉरियर। स्वसामर्थ्येन, स्वस्य बलेन, स्वयं की शक्ति से, बाय वंस ओन कैपेबिलिटी। शौर्येण, शूरतायाः कारणेन, शूरता से, विद ब्रेवरी। चिरम, बहुकालम, बहुत काल तक, फॉर लॉन्ग टाइम। जगति, विश्वे, संसार में, इन द वर्ल्ड। आचंद्रार्कम,
सूर्यस्य चंद्रस्य च अस्तित्वपर्यन्तं, जब तक सूर्य और चंद्र हैं, as long as the sun and the moon are there, गणनासु श्रृंखलासु गिनतियों में, amongst the consideration of, महत्तमम बहुश्रेष्ठम बहुतों में श्रेष्ठ, बेस्ट अमोंग द ग्रेट्स। अत्र मातृभाषया अर्थं लिखन्तु इत्यत्र रिक्तस्थानं वर्तते। स्वस्वमातृभाषया शब्दानाम् अर्थम् अत्र लिखन्तु। उच्चैः पठन्तु अवगच्छन्तु च। लङ् लकारः भूतकाले एतस्य लकारस्य प्रयोगः भवति। पठ धातुः परस्मैपदम्, एकवचनं, द्विवचनं, बहुवचनं। प्रथमपुरुषः अपठत्, अपठताम्, अपठन्। मध्यमपुरुषः अपठः, अपठतम्, अपठत्। उत्तमपुरुषः अपठम्, अपठाव, अपठाम। पृष्ठ संख्या 32। वयं वाक्येषु लङ्लकारस्य प्रयोगं पठामः। एकवचनं, द्विवचनं, बहुवचनम्। अत्र उदाहरणानि प्रदत्तानि सन्ति। प्रथमपुरुषः बालकः पाठम् अपठत्, बालकौ पाठम् अपठताम्, बालकाः पाठम् अपठन्। मध्यमपुरुषः त्वं पाठम् अपठः, युवां पाठम् अपठतम्, यूयं पाठम् अपठत्। उत्तमपुरुषः अहं पाठम् अपठम्, आवां पाठम् अपठाव, वयं पाठम् अपठाम। वयम् अभ्यासं कुर्मः। एकम्, अधः प्रदत्तानां प्रश्नानाम् एकपदेन उत्तरं लिखन्तु। क, राजस्थानस्य वीराङ्गनासु का सुविख्याता? रिक्तस्थानं। ख, उदयसिंहः कस्य पुत्रः? रिक्तस्थानं। ग, बनवीरः कं मारयितुं कुतन्त्रम् अरचयत्? रिक्तस्थानं। घ, कालान्तरे कः मेवाडस्य राजा अभवत्? रिक्तस्थानं। ङ, पन्नाधायायाः निर्णयः कीदृशः आसीत्? रिक्तस्थानं। च, महाराणा प्रतापः केषां हृदये चिरं स्थानं प्राप्नोत्? रिक्तस्थानं। 2, अधः प्रदत्तानां प्रश्नानां पूर्णवाक्येन उत्तरं लिखन्तु। पन्नाधायायाः आर्तरूपेण एकं चित्रं प्रदत्तमस्ति। प्रश्नः, क, पन्नाधाया कस्य अद्वितीयम् उदाहरणमस्ति? ख, महाराणा संग्रामसिंहस्य पुत्रौ कौ आस्ताम्? घ, दुष्टबुद्धिः बनवीरः किम् अचिन्तयत्? घ, बनवीरस्य कुतन्त्रं ज्ञात्वा पन्नाधाया किम् अकरोत्? ङ, आचन्द्रार्कं किं तिष्ठति? च, पन्नाधायायाः बलिदानं किं शिक्षयति? एतेषाम् उत्तराणि आत्मना लिखन्तु। पृष्ठसङ्ख्या 33। प्रश्नसङ्ख्या 3। उदाहरणानुसारम् उचितैः पदैः रिक्तस्थानानि पूरयन्तु। एकवचनं, द्विवचनं, बहुवचनम्। अत्र एकम् उदाहरणं प्रदत्तमस्ति। क भागे यथा अमिलत्, अमिलताम्, अमिलन्। एवं प्रकारेण सर्वेषां पदानां रिपीट् सर्वाणि पदानि दृष्ट्वा रिक्तस्थानेषु उचितपदं लिखन्तु। ख, रिक्तस्थानम् अवदतं, रिक्तस्थानं। ग, अखादः, रिक्तस्थानं, रिक्तस्थानं। घ, रिक्तस्थानं, रिक्तस्थानं अलिखन्। ङ, रिक्तस्थानं अरक्षाव, रिक्तस्थानं। च, रिक्तस्थानं, रिक्तस्थानं अपिबत्। छ, अपृच्छं, रिक्तस्थानं, रिक्तस्थानं। ज, रिक्तस्थानं अमारयतां, रिक्तस्थानं। झ, रिक्तस्थानं, रिक्तस्थानं अभवाम्। प्रश्नसङ्ख्या 4। वाक्यानि पठित्वा उदाहरणानुसारं वचनपरिवर्तनं कुर्वन्तु। एकवचनं, द्विवचनं, बहुवचनम्। अत्र कभागे द्विवचनम् इत्यस्य उदाहरणं दत्तमस्ति। सर्वम् आत्मना कुर्वन्तु। उदाहरणमस्ति यथा क, सः शालाम् अगच्छत्। द्विवचने लिखितमस्ति तौ शालाम् अगच्छताम्।
अग्रे रिक्तस्थानं। ख बालिका पद्यम् अलिखत्, रिक्तस्थानं रिक्तस्थानं। ग शिक्षकः अवदत्, रिक्तस्थानं रिक्तस्थानं। घ सः चित्रम् अपश्यत्, रिक्तस्थानं रिक्तस्थानं। ङ त्वम् अक्रीडः, रिक्तस्थानं रिक्तस्थानं। च त्वं जलम् अनयः, रिक्तस्थानं रिक्तस्थानं। च अहं मन्दिरम् अगच्छम्, रिक्तस्थानं रिक्तस्थानं। ज अहं मधुरम् अखादम्, रिक्तस्थानं रिक्तस्थानं। रिक्तस्थानेषु उचितानि उत्तराणि लिखन्तु। प्रश्नसङ्ख्या 5। उदाहरणानुसारं रेखाङ्कितानि पदानि आश्रित्य प्रश्ननिर्माणं कुर्वन्तु। यथा अत्र एकम् उदाहरणं प्रदत्तमस्ति। महाराणासङ्ग्रामसिंहस्य इति रेखाङ्कितं पदमस्ति भ्राता पृथ्वीराजः। अत्र रिक्तस्थानपदस्थाने कस्य इति रेखाङ्कितं पदं लिखितं। कस्य भ्राता पृथ्वीराजः एवं प्रकारेण प्रश्ननिर्माणं कृतमस्ति। एवं ज्ञात्वा अन्यान् आत्मना कुर्वन्तु। क सः अचिन्तयत्, सः इति रेखाङ्कितं पदम् अग्रे रिक्तस्थानं। ख शयनस्थाने चन्दनं शायितवती, शयनस्थाने इति रेखाङ्कितं पदम् अग्रे रिक्तस्थानं। पृष्ठसङ्ख्या 34 ग राष्ट्रहितं श्रेष्ठं, राष्ट्रहितम् इति रेखाङ्कितं पदम् अग्रे रिक्तस्थानं। घ वनवीरः चन्दनम् अमारयत्, चन्दनम् इति रेखाङ्कितं पदम् अग्रे रिक्तस्थानं। ङ तस्याः निर्णयः अकल्पनीयः आसीत्, तस्याः इति रेखाङ्कितं पदम् अग्रे रिक्तस्थानं। च उदयसिंहः मेवाडस्य राजा अभवत्, उदयसिंहः इति रेखाङ्कितं पदम् अग्रे रिक्तस्थानं। छ मम प्रतिस्पर्धी न स्यात्, अत्र मम इति रेखाङ्कितं पदम् अग्रे रिक्तस्थानम्। उचितानि वाक्यानि अत्र प्रश्नरूपेण लिखन्तु। प्रश्नसङ्ख्या 6। उदाहरणानुसारम् अधः प्रदत्तानां पदानां सन्धिं कुर्वन्तु। यथा विद्याधन अभ्यासः, विद्याभ्यासः। एवं प्रकारेण सर्वेषाम् उत्तराणि लिखन्तु। क मम धन अपि, रिक्तस्थानं। ख विद्याधन अर्थी, रिक्तस्थानं। ग सह धन अनुभूतिः, रिक्तस्थानं। घ कविधन इन्द्रः, रिक्तस्थानं। ङ गिरिधन ईशः, रिक्तस्थानं। च वेदधन अलङ्कारः, रिक्तस्थानं। छ दैत्यधन अरिः, रिक्तस्थानं। ज सुधन उक्तिः, रिक्तस्थानं। रिक्तस्थानेषु उचितपदानि सन्धियुक्तानि उचितपदानि लिखन्तु। प्रश्नसङ्ख्या 7। उदाहरणानुसारम् अतः प्रदत्तानि वाक्यानि वर्तमानकाले लट् लकारे परिवर्तयन्तु। यथा पन्नाधाया राज्यम् अरक्षत्, अत्र उदाहरणं दत्तमस्ति पन्नाधाया राज्यं रक्षति, अर्थात् प्रश्नः अस्ति भूतकाले अस्य परिवर्तनं वर्तमानकाले करणीयमस्ति। प्रश्नः क उदयसिंहः वीरः आसीत्, रिक्तस्थानं। ख अहं तत् सर्वम् अपश्यम्, रिक्तस्थानं। ग वनवीरः कुतन्त्रम् अकरोत्, रिक्तस्थानं। घ त्वं शयनस्थानम् अगच्छः, रिक्तस्थानं। ङ ते कथाम् अपठन्, रिक्तस्थानं। पृष्ठसङ्ख्या 35 च धात्री उदयसिंहम् अपृच्छत्, रिक्तस्थानं। छ वयं शूराः अभवाम, रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखन्तु। योग्यताविस्तरः 1। सामान्यतः भूतकाले लङ्लकारस्य स्थाने तवतु प्रत्यान्तपदस्य प्रयोगः क्रियते। धातुः लट्लकारः वर्तमानकालः, लङ्लकारः भूतकालः, तवतु प्रत्यान्तपदं पुल्लिङ्गं स्त्रीलिङ्गं च। पठ, पठति, अपठत्, पठितवान् अथवा पठितवती। लिख, लिखति, अलिखत्, लिखितवान् अथवा लिखितवती। खाद, खादति, अखादत्, खादितवान् अथवा खादितवती। पिब, पिबति, अपिबत्, पीतवान् अथवा पीतवती। रक्ष, रक्षति, अरक्षत्,
रक्षितवान् अथवा रक्षितवती, क्री करोति अकरोत्, कृतवान् अथवा कृतवती, भू भवति अभवत्, भूतवान् अथवा भूतवती, मिल मिलति अमिलत्, मिलितवान् अथवा मिलितवती, चल चलति अचलत्, चलितवान् अथवा चलितवती, गम गच्छति अगच्छत्, गतवान् अथवा गतवती, नय नयति अनयत्, नीतवान् अथवा नीतवती, स्मर स्मरति अस्मरत्, स्मृतवान् अथवा स्मृतवती, त्यज त्यजति अत्यजत्, त्यक्तवान् अथवा त्यक्तवती, पृच्छ पृच्छति अपृच्छत्, पृष्टवान् अथवा पृष्टवती, तिष्ठ तिष्ठति अतिष्ठत्, स्थितवान् अथवा स्थितवती, दृश पश्यति अपश्यत्, दृष्टवान् अथवा दृष्टवती, क्रीड क्रीडति अक्रीडत्, क्रीडितवान् अथवा क्रीडितवती। पृष्ठ संख्या 37उत्तरशतम्। 2 राज्यस्य 7 अङ्गानि भवन्ति। प्रथमः स्वामी, द्वितीयः अमात्यः, तृतीयः सुहृत्, चतुर्थः कोशः, पञ्चमः राष्ट्रं, 6 दुर्गं, 7 बलम्। एतानि सुदृढानि चेत् राष्ट्रं सुदृढं भवति। 3 प्राचीनकाले युद्धेषु विविधव्यूहानां रचना क्रियते स्म, यथा चक्रव्यूहः, गरुडव्यूहः, सर्पव्यूहः, मकरव्यूहः, अर्धचन्द्रव्यूहः, मण्डलव्यूहः, ओरमीव्यूहः, क्रौञ्चव्यूहः, वज्रव्यूहः च इत्यादयः व्यूहाः। अत्र अधोभागे एतेषां कानिचन चित्राणि प्रदत्तानि सन्ति। प्रथमः गरुडव्यूहस्य चित्रमस्ति। गरुडव्यूहः गरुडपक्षिणः आकृतिं धारयति। अत्र सैनिकाः गरुडपक्षिणः आकृतिं धारयित्वा तिष्ठन्ति। द्वितीयः अस्ति चक्रव्यूहः। महाभारतकाले सुदृढो अयं व्यूहः। अभिमन्युः अस्य मृत्युः चक्रव्यूहकारणेन अभवत्। वज्रसमानेन एषः व्यूहः भवति। अस्य 7 द्वाराणि भवन्ति। तृतीयः अस्ति औरामीव्यूहः अथवा सर्पाकारः व्यूहः। अयं व्यूहः सर्पाकृतिं धारयति। सर्पाकृतौ सैनिकाः युद्धरचनां कुर्वन्ति। शत्रुः च विस्मितः भवति। अन्यतमः अस्ति श्रीन्घातकाव्यूहः। एषः व्यूहः भवनसदृशः वर्तते। अस्य 3 त्रिपुटाः भवन्ति। भवनाकृतिवत् एषः प्रतीयते। अन्यतमः अस्ति क्रौञ्चव्यूहः। अस्य आकृतिः क्रौञ्चपक्षीसदृशं वर्तते। अत्र भेदः सामान्यः न भवति। अन्यतमः अस्ति अर्धचन्द्राकारः व्यूहः। अर्धचन्द्रव्यूहः इति अपि कथ्यते। सैनिकाः अर्धचन्द्र आकृतिवत् युद्धे तिष्ठन्ति। इमाः व्यूहरचनाः महाभारतकाले प्रसिद्धाः आसन्। तत्र एतेषां प्रयोगः शत्रुसेनायै कृतः आसीत्। परियोजनाकार्यं। भारतीयानां वीराङ्गनानां चित्राणि सङ्गृह्य तासां पराक्रमं सारांशरूपेण स्वभाषया लिखन्तु। यथा लक्ष्मीबाई, पद्मावती, कित्तूरुराणी चन्नम्मा, रुद्रम्मादेवी, झलकारी, रानी हाडी चेत्यादीनाम्। इति 12 पाठः समाप्तः। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत्, वाचनस्वरः डॉ चञ्चल झा, निर्माणसहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी।
प्रस्तुतिः च CIET NCERT नवदेहली भारतम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं। ध्वन्याङ्कनं वीरेन्द्र रावत। वाचनस्वरः डॉक्टर चंचल झा। निर्माण सहयोगिनः कुसुमलता। निर्देशनं निर्माणं च विमलेश चौधरी। प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।